बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत महापुराण चतुर्थ स्कंधे अथ त्रयोदशो अध्यायः। सूत उवाच निसम्यक् कौसारवीणोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभावो भगवत्यधोक्षजे प्रष्टुं पुनस्तं विदुरः प्रचक्रमे। श्री विदुर उवाच केते प्रचेतसो नाम कस्यापत्यानि सुव्रत कस्यान्भवाये प्रख्यातः कुत्र वा शत्रुमाशत मन्ये महाभागवतं नारदं देवदर्शनं येन प्रोक्तः क्रियायोगः परिचर्या विधिर्हरेः स्वधर्मशीलैः पुरुषैर्भगवान् यज्ञपुरुषः युज्यमानो भक्तिमता नारदेन नेरितः किल यास्ता देवर्षिणा तत्र वर्णिता भगवत कथा मह्यं शुश्रूषवे ब्रह्मन् कात्स्येनाचष्टुमर्हसि। श्री मैत्रेय उवाच ध्रुवस्य चोत्कलः पुत्रः पितरि प्रस्थिते वनं सार्वभौमश्रियं नैच्छदधि राजासनं पितुः सार्वभौमश्रियं नैच्छद् अधिराजासनं पितुः सजन्मनोपशान्तात्मा निस्सङ्गः समदर्शिनः ददर्श लोके विततम् आत्मानं लोकमात्मनि आत्मानं ब्रह्मनिर्वाणं प्रत्यस्तमितविग्रहम् अवबोधरसैकात्म्यम् आनन्दम् अनुसन्ततम् अव्यवच्छिन्नयोगाग्नि दग्धकर्मं मलाशयं स्वरूपं वरुन्धानो नात्मनोऽन्यं तदैक्षत जडान्धबधिरोन्मत्त मूकाकृतिर्तन्मतिः लक्षितः पथि बालानां प्रशान्तार्चिर्वानलः मत्वा तं जडमुन्मत्तं कुलवृद्धाः समन्त्रिणः वत्सरं भूपतिं चक्रुर्यवीयान् सम्भ्रमेः श्रुतं स्वर्वीथिर्वत्सरश्रेष्ठा भार्याशूतषडात्मजान् पुष्पार्णं तिग्मकेतुं च इषमूर्जं वसुं जयं पुष्पार्णस्य प्रभा भार्या दोषा च द्वे बभूवतुः प्रातर्मध्यं दिनं सायम् इति ह्यासन् प्रभासुताः प्रदोषो निशिथो व्युष्ट इति दोषा सुतास्त्रयः व्युष्टः सुतं पुष्करिण्यां सर्वतेजसमादधे सचक्षुः सुतमाकूत्या पत्न्यां मनुं बापः मनोरसूत महिषी विरजान्नडबलासुतान् पुरुं कुत्सं त्रितं द्युम्नं सत्यवन्तं व्रतम् अग्निष्टोममतिरात्रं प्रद्युम्नं शिविमुल्मुखम् उल्मुखो जनयत पुत्रान् पुष्करिण्यां षडुत्तमान् अङ्गं सुमनसं ख्यातिं क्रतुमङ्गिरसं गयम्
सुनीताङ्गस्य या पत्नी शुशुबेबेन्मुल्बणं यद्दौ हुसील्यात्स राजर्षिर्निर्विन्नो निर्गात्पुरात् यमङ्गसेपुः कुपिता बागवज्रा मुनयः किल गतासोस्तस्य भूयस्ते ममन्थुर्दक्षिणं करम् अराजके तदालोके दस्युभिः पीडिताः प्रजा जातो नारायणांसेन पृथुराद्यः क्षितीश्वरः। श्री विदुरवाच तस्य शीलनिधेः साधुर्ब्रह्मण्यस्य महात्मनः राज्ञः कथं भूद्दृष्टा प्रजा यद्विमना ययौ किं बाहोवेन उद्दिश्य ब्रह्मदण्डं युयुजन् दण्डव्रतधरे राज्ञी मुनयो धर्मकोविदाः नावध्येयः प्रजापालः प्रजाभिर्घवानपि यदसौ लोकपालानां बिभर्त्योजः स्वतेजसा एतदाख्याहि मे ब्रह्मन् सुनीतात्मचेष्टितं श्रद्धानाय भक्ताय त्वं परावरवेत्तमः। श्री मैत्रेय उवाच अंगोश्वमेधं राजर्षि राजहारमहाक्रतुं नाजगमुर्देवतास्तस्मिन् आहूता ब्रह्मवादिभिः तमूचुर्विस्मितास्तत्र यजमानम् अर्थत्वजः हविषिं हूयमानानि न ते गृह्णन्ति देवताः राजन् हविष्य दुष्टानि श्रद्धया साधितानि ते छन्दांस्य यातयामानि योजितानि धृतव्रतैः न द्विधामेह देवानां हेलनं वयमन्वपि यन्न गृह्णन्ति भागान् स्वान् ये देवाः कर्मसाक्षिणः। श्री मैत्रेय उवाच अंगो द्विजवचः श्रुत्वा यजमानः सुदुर्मनाः तत्प्रष्टुं व्यसृजद्वाचं सदस्यांस्तदनुज्ञया नागच्छन्त्याहुता देवा न गृह्णन्ति ग्रहानिह सदस्यपतयो ब्रूत किं वद्यं मया कृतं सदस्यपतय ऊचुः नारदेवेः भवतो नाघं त्वन्मनाक् स्थितम् अस्त्येकं प्राक्तनेमघम् यदि हेद्रक् त्वमप्रजः तथा साधय भद्रं ते आत्मानं सुप्रजं नृप इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुक् तथा स्वभागधेयानि ग्रहीष्यन्ति दिवौकसः यद्यज्ञपुरुषः साक्षात् अपत्याय हरिर्व्रतः तास्तान् कामान् हरिर्दद्याद्यान् यान् कामयते जनः आराधितो तथैवैष यथा पुंसां फलोदयः इति व्यवसिता विप्रास्तस्य राज्ञः प्रजातये पुरोडाशं निर्वपन् सिपिवेष्टाय विष्णवे तस्मात् पुरुष उत्तस्थो हेममाल्यमलाम्बरः हिरण्मयेन पात्रेण सिद्धमादाय पायसं सविप्रानुमतो राजा गृहीत्वाञ्जलिनौदनम् अवघ्राय मुदा युक्तः प्रादात्पत्न्या उदारधीः सा तत्पुंसवनं राज्ञी प्रास्य वै पत्युरादधे गर्भं काल उपाव्रते
कुमारं शुशुवे प्रजा स बाल एव पुरुषो मातामहमनुव्रतः अधर्माशोद्भवं मृत्युं तेनाभवद् धार्मिकः ससरासनमुद्यम्य मृगयोर्वनगोचरः हत्स्य साधुर्मृगान् दीनान् वेणुषावित्यरौज्जनः आक्रीडे क्रीडतो बालान् वयस्यान्नतिदारुणः प्रसह्य निरनुक्रोशः पशुमारं मारयत् तं विचक्ष्य खलं पुत्रं शासनैर्विविधैर्नृपः यदा न शासितुं कल्पो भ्रशमासीत् सुदुर्मनाः प्रायेणाव्यर्चितो देवो ये प्रजागृहमेधिनः कदपत्यभृतं दुःखं येन विन्दति दुर्भरं यतः पापीयसी कीर्तिर्धर्मश्च महान् नृणां यतो विरोधः सर्वेषां यत आधिरन्तकः कस्तं प्रजापदेशं वै मोहबन्धनमात्मनः पंडितो बहुमन्येत यदर्थाः क्लेशदाग्रहः कदपत्यम्बरं मन्ये सदपत्याच्छुचां पदात् निर्वेदेत ग्रहान् मर्त्यो यत् क्लेशनिबहाग्रहाः एवं स निर्विण्डमना नृपोग्रहाः निशीथ उत्थाय महोदयोदयात् अलब्धनिद्रोनुपलक्षितो नृभिर्हित्वा गतो विनशुभं प्रसुप्तां विज्ञाय निर्वेद्य गतं पतिं प्रजाः पुरोहितामात्य सुहृद्गणादयः विचेक्युरुर्व्यामतिशोककातरा यथा निगूढं पुरुषं कुयोगिनः अलक्षयन्तः पदवीं प्रजापतेर्हतोद्यमः प्रत्युपसृत्य ते पुरीं ऋषीन् समेतानभिवन्द्य शाश्वतोन् न्यवेदयन् पौरवभर्तविप्लवम् इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां चतुर्थे स्कन्धे त्रयोदशोऽध्याय। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्। बोलो गुरुदेव भगवान की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।